नमस्ते शुभसन्ध्या। तो ओएसएसटीटी विंशति चतुर्विंशतिवर्षस्य ये छात्राः सन्ति तेषां कृते पुनरेकवारं स्वागतम् अस्ति। अद्य वयं तृतीय अन्वितेः इत्युक्ते प्रथम अन्वितेः तृतीयभागे यः अंशः अस्ति भाषाशिक्षणस्य सुगमकौशलानां सम्पर्के तद्विषये सम्प्रति चर्चां कुर्मः एव। वयमपि जानीमः भाषाशिक्षणार्थं चत्वारि कौशलानि भवन्ति। एकं भवति श्रवणं, भाषणं, पठनं, लेखनमिति। ते चतुर्षु कौशलेषु अद्य अस्माभिः चर्चा कृतविषयः भवति एव श्रवणकौशलविषये। तर्हि अचिरात् एव आरम्भं कुर्मः। श्रवणकौशलविषये चर्चां कुर्मः। किं नाम श्रवणं, श्रवणं कतिविधं, कस्मिन् सोपाने कस्य श्रवणस्य विकासः भवेत्, एतेषु सर्वेषु विषयेषु अस्माकं चर्चा सम्प्रति भविष्यति एव। तर्हि आरम्भं कुर्मः। ये नूतनाः सन्ति भवन्तः अस्माकं सोशियल् मीडिया हेण्डल् मध्ये फलो कर्तुम् इत्यादिकं कर्तुम् अर्हन्ति। इन्स्टाग्राम् मध्ये फलो कुर्वन्ति चेत् ततः भवन्तः नियुक्तिसम्पर्के सूचनाः प्राप्स्यन्ति। टेलिग्राम् तः भवन्तः पुनश्च PDF आदिकं प्राप्स्यन्ते एव। ते आरम्भं कुर्मः। प्रारम्भिकसमये संस्कृतशिक्षणस्य सामान्यम् उद्देश्यं महत्त्वम् इति विषये चर्चा तु अभवत् एव। यदि भवन्तः वीडियो न दृष्टवन्तः उपरि ऐ बटन् मध्ये अस्ति, गत्वा द्रष्टुं शक्नुवन्ति। माध्यमिकस्तरे संस्कृतशिक्षा महत्त्वम् एतदपि समाप्तं जातं। संस्कृतशिक्षा सुगमकौशलानां सम्पर्के सम्प्रति चर्चां कुर्मः एव। ते आरम्भं कुर्मः। तत्रैव अंशः एकं भवति एव श्रवणमिति। अतः श्रवणकौशलसम्पर्के चर्चा भविष्यति। यदि वयं पश्यामः, बालाः प्रतिदिनं 45 अर्थात् 45% किं कुर्वन्ति, शृण्वन्ति। पुनश्च 35% 35% किं कुर्वन्ति, वदन्ति। अनन्तरं यद् भवति 25% तत् ते किं कुर्वन्ति, पठन्ति अथवा लिखन्ति। अर्थात् तत्र तेषां मुख्यं किम् अस्ति, श्रवणम् अत्यन्तं महत्त्वपूर्णम् अस्ति एव। यदि सम्यक् रीत्या श्रवणं भवति तर्हि कथनं, लेखनं, भाषणं सर्वं सम्यक् रूपेण भविष्यति। तर्हि श्रवणकौशलम् अस्माकं जीवनस्य कृते अत्यन्तम् आवश्यकं भवति। वयमपि पश्यामः, ये महानुभावाः भवन्ति, ये महापुरुषाः भवन्ति, ते श्रवणार्थम् अधिकः उत्साही न भवन्ति एव। ते उत्तमश्रवणयुक्ताः भवन्ति। ये सम्यक् रूपेण शृण्वन्ति, ते सम्यक् रूपेण वदन्ति। तेषां ज्ञानस्य आहरणस्य अपि शक्तिः अपि तथैव भवति एव। तर्हि पश्यामः, भाषाकौशलानां विषये यदा वयं पश्यामः, अस्माकं मस्तिष्कं किं करोति, श्रवणं पठनद्वारा विषयान् ग्रहणं करोति। एतत् किञ्चित् स्मरणे स्थापयन्तु। भाषाकौशलानि तु चतुर्विभागेषु विभक्ताः सन्ति, किन्तु विषयं ग्रहीतुम् अस्माकं कौशलद्वयं भवति। एकं भवति श्रवणम्, अपरमेकम् अस्ति पठनम् इति। तथा विषयं अभिव्यक्तिं कर्तुम् अस्माकं कौशलद्वयम् एकम् अस्ति भाषणम्, अपरमेकम् अस्ति लेखनम् इति। तर्हि भाषाशिक्षणविषये पश्यामः, श्रवणात् प्रयोगं प्रत्येव शिक्षणम् इति उच्यते। शिक्षणं नाम किं, श्रुतवन्तः तद् यदा प्रयोगं प्रति गच्छामः तदेव किं भवति, शिक्षणम् इति उच्यते एव। शिक्षणकौशलं मुख्यतः द्विविधं। वास्तविकरूपेण शिक्षणकौशलं द्विविधं। किं किम्, एकम् अस्ति मौखिकम्, अन्यमेकम् अस्ति लिखितम् इति। तस्य अन्यपि नामद्वयं भवति, यथा ग्रहणात्मक, अभिव्यक्त्यात्मक। एतदपि स्मरणे स्थापयन्तु, एकवारं परीक्षायाम् आसीत् एव। ग्रहणात्मककौशलम्, अभिव्यक्त्यात्मककौशलं। ग्रहणात्मककौशलं द्विविधम्, अभिव्यक्त्यात्मककौशलं द्विविधं भवति। ग्रहणात्मककौशलं नाम किं न, येन छात्राः विषयान् ग्रहणं कुर्वन्ति, यथा श्रवणं, पठनम्, एतेन अस्माकं विषयग्रहणं भवति। अभिव्यक्तिमध्ये किं भवति, अभिव्यक्तिमध्ये भाषणं, लेखनम्। अभिव्यक्ति अर्थात् विषयं यदा वयम् अभिव्यक्तिं कुर्मः, प्रकाशनं कुर्मः, विषयान् वदामः, तदेव भवति अभिव्यक्तिः इति। ते पश्यामः एव, भाषाशिक्षणं मुख्यतः द्विधा, एकमस्ति लिखितम्, अन्यमेकमस्ति मौखिकम् इति। ग्रहणकौशलम् अथवा अभिव्यक्तिकौशलनाम्ना अपि तद्वयं कौशलद्वयमपि परिचितं भवति। ग्रहणकौशलमध्ये श्रवणम् एवं पुनश्च किं भवति, पठनम् इति भवति। पुनश्च अभिव्यक्तिमध्ये भाषणं, पुनश्च लेखनम् इति भवति। ग्रहणकौशलं भवति एतद्वयं। किञ्चित् अहं मार्क् करोमि, भवन्तः पश्यन्तु। तत्र अभिव्यक्तिकौशले भाषणं, पुनश्च लेखनम् इति भवति। मौखिककौशलं कतिविधम् इति अपि प्रश्नः भवति। मौखिककौशलमपि द्विविधं भवति। एतद् उपरि यदस्ति तद् मौखिककौशलं। यथा श्रवणं, भाषणम्, एतद् अस्माकं मौखिककौशलद्वयं भवति। तद्वदेव पठनं पुनश्च लेखनम् अस्माकम् एतद् भवति लेखन इत्युक्ते लिखितकौशलम् इत्युक्ते लिपिद्वारा भवति एव। अस्तु, एतत् किञ्चिदपि स्मरणे भवतां भवेदेव। लिखितकौशलं नाम किं, लिखितकौशलमपि द्विविधम्। एकं भवति पठनं, लेखनं। मौखिककौशलमपि द्वयं भवति, एकं भवति श्रवणम्, अन्यमेकम् अस्ति भाषणम् इति। अत्रापि किञ्चित् भवन्तः स्पष्टरूपेण अपि अवगन्तुम् अर्हन्ति चित्रद्वारा, डैग्राम् द्वारा। यथा पश्यन्तु, श्रवणं कौशलं द्विविधम्। एकमस्ति किम्, अग्रे चर्चां कुर्मः। अस्माकं मौखिककौशलं द्वयं, किं किम् इत्युक्ते श्रवणं, पुनश्च पठनं। लिखितकौशलद्वयम्, एकमस्ति भाषणम्, अन्यमेकमस्ति लेखनम् इति। मौखिकभाषामध्ये एते अन्तर्भुक्ताः भवन्ति, लिखितभाषामध्ये एते अन्तर्भुक्ताः भवन्ति एव। अस्तु, चलामः एव।
यदा अस्माकं भाषाज्ञानं प्रति वयम् अस्माकम् ऊर्ध्वगतेः आवश्यकता भवति तदर्थं किं भवति एतादृशानां कौशलानाम् आवश्यकता भवति एकं सामान्यम् उदाहरणं वदामि भवन्तः यदि भवतः गृहसमीपस्थे यदि केचन यदि केरलं तमिल्नाडु अथवा कुत्रचित् अपि गच्छन्ति तत्र कार्यं कर्तुं तत्रत्य भाषां ते शीघ्रातिशीघ्रं वक्तुं समर्थः भवन्ति तस्य कारणं किं तत्र सः कारणं वदति न सः चतुर्णां कौशलानां सः प्रयोगं करोति प्रारम्भिकसमये सः शृणोति श्रवणात् परमेव वदति एतदेव अस्माकं किम् अस्ति भाषाशिक्षणाय उत्तमं सोपानं भवति विद्यालयस्तरे वयं पश्यामः प्रारम्भिकसमये संस्कृतस्य श्रवणं तु नास्ति कुत्रापि भाषणमपि नास्ति तत्र साक्षात् अस्माकं किं भवति पठनस्य आरम्भः भवति तस्मात् कारणात् छात्राणां किं भवति संस्कृतशिक्षणे प्रगतिः न दृश्यते पठनं लेखनम् अनन्तरं श्रवणम् अथवा भाषणम् इति आगच्छति यथा तत्र यत् चेन्नै गच्छति चेन्नै मध्ये स्थित्वा पञ्चदिनानि अथवा एकमासं स्थित्वा सः तत्रत्य भाषामपि तमिळ्भाषां वक्तुम् अर्हति सः केरलं प्रति गच्छति तत्रत्य भाषामपि सः वक्तुं समर्थः भवति मलयाळं भाषां वक्तुं समर्थः भवति तस्य कारणं किं सः तां भाषां शृणोति व्यवहारे आनयति अनन्तरं सः वक्तुम् अर्हति एव अतः एषा भवति ऊर्ध्वगतिः अर्थात् श्रवणं लेखनं प्रति गन्तव्यम् ऊर्ध्वगतिः विपरीतगतिः भवति लेखनतः श्रवणं प्रति यथा अस्माकम् उत्कले प्रचलितं भवति इङ्ग्रेजी भाषा संस्कृतभाषा हिन्दीभाषां पश्यन्तु हिन्दीभाषायाम् ऊर्ध्वगतिछात्राणां प्राप्तिः भवति ते न जानन्ति किं हिन्दीभाषा इति ते कार्टून् प्रारम्भिकसमये पश्यन्ति दूरवाणीं पश्यन्ति दूरदर्शनं पश्यन्ति तत्र ते दृष्ट्वा एव किं कुर्वन्ति न हिन्दीभाषां किञ्चित् सामान्यरूपेण शृण्वन्ति श्रवणात् परं वक्तुं प्रयत्नं कुर्वन्ति अनन्तरं पठन्ति चेत् सरलं भवति एव अस्तु इदानीं वयं श्रवणकौशलविषये चर्चां कुर्मः श्रवणकौशलं नाम किं नाम कर्णाभ्यां ध्वनिग्रहणं श्रवणम् इति उच्यते वयम् एतत् तु जानीमः एव श्रवणं नाम किं नाम कर्णद्वारा एव अस्माकं श्रवणं भवति एव श्रवणक्रिया वयं नासिकाद्वारा न भवति श्रवणक्रिया अस्माकं केन भवति इत्युक्ते कर्णाभ्यां भवति कर्णाभ्यां ध्वनिग्रहणम् एव श्रवणं कर्णाभ्यां यद् ध्वनिः अस्माकं कर्णं प्रति गच्छति तदेव श्रवणम् अस्ति श्रवणकौशलं भाषायां प्राथमिककौशलं पूर्वमेव उक्तवान् किं तत्र स्पष्टता भवेत् सर्वेषाम् अस्माकं प्रथमकौशलं किं नाम तद्भवति श्रवणकौशलम् इति श्रवणात् परम् अर्थबोधात्मिका शक्तिः जायते श्रवणानन्तरं किं भवति अर्थम् अवबोधात्मिका अर्थं वयं बोधितुम् अर्थस्य ज्ञातुं वयं प्रयत्नं कुर्मः अर्थ अवबोधात्मिका शक्तिः जायते अर्थात् वर्धनं भवति एव अर्थबोधकस्य बाधकः श्रोता वक्ता च अर्थं यदि अवबोधनं न भवति तस्य कारणं द्वयं भवति एकः भवति श्रोता यः वदति सः सम्यक् रूपेण न वदति अथवा यः वक्ता अस्ति तस्य कर्णे दोषः अस्ति यदि अहं सम्यक् रूपेण न वदामि भवन्तः अपि विषयान् अवगन्तुमपि न शक्नुवन्ति यदि अहं सम्यक् रूपेण वदामि तत्रापि किं भवति भवन्तः यदि सम्यक् रूपेण श्रोतुं न अर्हन्ति तस्य कारणं भवतः कर्णे दोषः अस्ति अर्थस्य अवबोधे अर्थम् अवगन्तुं यदि दोषः कस्यचित् अस्ति तस्य कारणं किं भवति तत्र श्रोतः वक्ता इति भवति एव एकं लघु उदाहरणं वदामि अहं तत्र PG छात्राणां कृते अहं पाठयन् आसम् एव महाविद्यालये PG द्वितीयवर्षस्य छात्राः सन्ति तत्र एकं पदम् आगतं गृहस्य निर्माणात् पूर्वं प्रारम्भिके समये सुरालयस्य निर्माणः करणीयः इति सुरालयः इति शब्दस्य अर्थं किं भवति सुरालयः इत्युक्ते देवालयः सुरालयः इत्युक्ते मदिरालयः न छात्राः मदिरालयः इति चिन्तितवन्तः अनन्तरं पुनश्च किञ्चित् बोधयामि सुरालयः इत्युक्ते देवालयः इति अर्थात् अत्र अर्थबोधनस्य अपि सन्देहः भवति किमर्थं नाम अहं कदाचित् सु इति शब्दस्य सम्यक् रूपेण उच्चारणं न कृतवान् तेषां मनसि अथवा किं तेषां कर्णेषु दोषो स्यात् एव अस्तु अग्रे पश्यामः श्रवणकार्यं प्रदूषणेन अध्यापनं मूल्याङ्कनं च न्यूनं भवति यदि प्रदूषितं भवति तर्हि अस्माकम् अध्यापनं मूल्याङ्कनम् उभयमपि समस्यायुक्तं भवति अर्थात् यदि तादृशी स्थाने यदि अस्माकं शिक्षाव्यवस्था चलति यत्र अधिका यानानि गच्छन्ति शान्तपरिवेशः नास्ति तत्र अस्माकं किं भवति शिक्षाव्यवस्था अत्यन्तं न्यूनं भवति एव मूल्याङ्कनं न्यूनं भवति अध्यापनमपि न्यूनं भवति एव लक्ष्यं किम् अस्ति श्रवणकौशलस्य विकासे काञ्चन साधनानि सन्ति यथा गुरुमुखात् शिक्षकस्य मुखात् अपि वयं भाषां श्रुत्वा अपि तस्य विकासं श्रवणकौशलस्य विकासं कर्तुं शक्नुमः परिवारस्य सदस्याः ये सन्ति तेषां मुखात् अपि वयं संस्कृतं श्रोतुं शक्नुमः अथवा तेन व्याजेन अपि अस्माकं श्रवणकौशलस्य विकासः भवति आकाशवाणी दूरवाणी ध्वनिमुद्रणयन्त्रं ध्वनिविस्तारकम् एतेषु स्थानेषु अस्माकं वयं ज्ञानं ग्रहीतुं शक्नुमः श्रवणकौशलस्य विकासं कर्तुं शक्नुमः एव पुनश्च भवति ह्रस्वदीर्घप्लुतवर्णानाम् उच्चारणं त्रिषु भागेषु समानं न भवति ह्रस्ववर्णस्य यथा उच्चारणं दीर्घवर्णस्य समान उच्चारणं न भवति एव उभयत्र भिन्नता भवति एव
प्लूतवर्णानामपि समानं न भवति। अतः यदा वयं वदामः तस्मिन् समये अस्माकं ह्रस्व दीर्घ प्लुत एतेषु भिन्नता भवेत्, येन छात्राः अपि अस्माकं भाषणं श्रुत्वा अपि अवगन्तुं शक्नुवन्ति यत् अच्छा एतस्य वर्णस्य उच्चारणं कीदृशं स्यात्, तस्य वर्णस्य उच्चारणं कीदृशं स्यात् इति। अग्रवर्ति अल्पप्राणमहाप्राणवर्णयोः प्रभेदः। ये वर्णाः अल्पप्राणाः सन्ति तेषाम् उच्चारणं, पुनश्च ये महाप्राणाः सन्ति तेषामेव उच्चारणे यथा भिन्नता भवेत् एव। स श ष एतेषाम् उच्चारणमपि सम्यक् भवेत्। इदानीमपि अहं महाविद्यालये पश्यामि, अस्माकं ये छात्राः सन्ति, इदानीं पृच्छामि एतस्य स प्रथमसकारस्य नाम किं, भवन्तः अपि कामेण्ट् बाक्स् मध्ये वदन्तु। तेषाम् उत्तरम् आगच्छति ग स अथवा डेङ्गा स इति। द्वितीय स इति पृच्छामि चेत् तत्र आगच्छति म स इति। तृतीय स मध्ये आगच्छति किं प स इति। भवन्तः एतेषां सत्रयाणां नाम किं वदन्ति तत् कामेण्ट् बाक्स् मध्ये वदन्तु। वास्तविकरूपेण एतेषां नामपि भिन्नं भिन्नं भवति, यथा तालव्य स, दन्त्य स, मूर्धन्य स इति। किन्तु अस्माकम् उच्चारणे अपि तथा स्यात् एव। तालव्यवर्णः आगच्छति चेत् तस्य उच्चारणं तथैव भवेत्। दन्त्यसकारस्थाने दन्त्यसकारस्य उच्चारणं भवेत्, तेन छात्राणामपि ज्ञानम् आगच्छति एव। महर्षि जैमिनेः एकं प्रसिद्धम् उक्तिः अस्ति, प्रसिद्धा उक्तिः अस्ति, स्तोत्रग्रहणैः लोके शब्दप्रसिद्धः। स्तोत्रग्रहणैः लोके शब्दप्रसिद्धः इति। स्तोत्र इति भवन्तः ग्रहणं कुर्वन्ति, तत्र प्रमुखः कः शब्दः एव अस्ति एव। श्रवणकौशलं प्रमुखतः द्विविधं भवति। किं च ते इत्युक्ते सामान्यश्रवणं पुनश्च चयनात्मकश्रवणम् इति। श्रवणकौशलं द्विविधम्, एकमस्ति किं सामान्यश्रवणम्, अपरम् एकमस्ति चयनात्मकश्रवणम् इति। सामान्यश्रवणविषये किं वदति न, कक्षायां स्वल्पस्मरणशक्तिसम्पन्नः छात्रः शिक्षकस्य मुखनिःसृतं वाणीं वारं वारं श्रुत्वा सम्यक् ज्ञानं प्राप्नोति, तदेव सामान्यश्रवणम् इति उच्यते। सामान्य इत्युक्ते किं, सामान्य इत्युक्ते सामान्य भवति एव। अर्थात् एकं विषयं यदि छात्रः वारं वारं शिक्षकमुखात् शृणोति, तेन तस्य किं भवति, ज्ञानं भवति। यथा उदाहरणम्, एकं व्यक्तिगत उदाहरणं वदामि। महाविद्यालये इदानीं पाठयामि, तत्र +3 फस्ट् इयर् मध्ये ये छात्राः सन्ति, तेषां कृते संस्कृतेन पाठयामि बहुषु समयेषु। मध्ये मध्ये ओडिया भाषा अपि पाठयामि, किन्तु बहुषु समयेषु अहं संस्कृतेन पाठयामि। इदानीं तेषाम् आगमनस्य प्रायः मासद्वयं सञ्जातः अथवा ततोधिकं जातं। ते वारं वारं मम मुखनिःसृतं वाणीं श्रुत्वा तेषामपि इदानीं ज्ञानम् आगतं यद् कुत्र किं भवति, कस्य अर्थः किम् इति। समानरूपेण PG प्रथमवर्षस्य अपि छात्राः सन्ति, ताः अपि तथा कुर्वन्ति। अहं संस्कृतेन पाठयामि, ते अपि अवगच्छन्ति एव। तस्य कारणं किं, तस्य कारणं भवति एव वारं वारं शिक्षकस्य मुखात् निःसृतं वाणीं श्रुत्वा तेषां मनसि भवति अच्छा एतस्य अर्थम् एवं भवेत् इति भावमपि अवगच्छन्ति एव। सामान्यश्रवणं वास्तविकरूपेण पञ्चभागेषु विभक्तं भवन्ति। एकमस्ति पर्याप्तश्रवणं, शान्तचित्तश्रवणं, एकाग्रश्रवणं, अनौपचारिकश्रवणं, वातायनश्रवणम्। एतेषां विषये अपि अग्रे विस्तृतरूपेण चर्चां कुर्मः एव। किं वदति, सामान्यश्रवणं कति भागेषु विभक्तम् इत्युक्ते पञ्चभागेषु। के च ते, पर्याप्त, शान्तचित्त, एकाग्र, अनौपचारिक, वातायन। आगच्छन्तु तेषां विषये पश्यामः। किञ्चित् एतेषां नामानि स्मरणे स्थापयन्ति, यतोहि किं भवति, कदाचित् परीक्षासु पृच्छति एव एतेषु कः सामान्यश्रवणस्य अन्तर्भुक्तः न इति। अत्र भवति पर्याप्तश्रवणविषयः। एकं विषयं वारं वारं श्रवणं पर्याप्तश्रवणं। पर्याप्तश्रवणम् इत्युक्ते किं न, एकं विषयं यदि भवन्तः वारं वारं शृण्वन्ति तदेव अस्ति पर्याप्तं। पर्याप्तम् इत्युक्ते कदा भवति, यदि भवन्तः कुत्रचित् भोजनाय गच्छन्ति, सः यदि बहुवारं ददाति, इतोपि ददाति, भवति किं पर्याप्तम् अभवत् इति। तदेव भवति किम् इत्युक्ते पर्याप्तश्रवणम् इति। एकं विषयं वारं वारं श्रवणं पर्याप्तश्रवणम् इति। द्वितीयः अस्ति शान्तचित्तश्रवणं। चित्त इत्युक्ते मनः, मनं शान्तं कृत्वा यदि भवन्तः पठन्ति, किं वदति न, स्थिरमनसि यदि एकं विषयं पठति तर्हि अवबोध्य विषयः अपि बोधगम्यः भवति। अर्थात् एकः कठिनः विषयः अस्ति, तं विषयं यदि भवन्तः वारं वारं पठन्ति किन्तु मनः स्थिरं कृत्वा, तर्हि कष्टविषयः अपि किं भवति, सरलं भवति। तदेव अस्ति शान्तचित्तश्रवणम्। एकाग्रश्रवणं, शिक्षकम् अभितः उपविश्य इन्द्रियान् एकीकृत्य यत् श्रवणं भवति। अर्थात् शिक्षकः पाठयति, अहमपि पश्यामि काश्चन बालिकाः भवन्ति तादृशीः, यदा अहं पाठयामि किमपि न अवगच्छन्ति, तथापि किं कुर्वन्ति, एकाग्रचित्तस्य एव उपविश्य शृण्वन्ति एव। तेन अपि व्याजेन तेषां किं भवति, किञ्चित् सामान्यरूपेण गति आगच्छति, श्रवणकौशले अपि वर्धनमपि तेषां भवति एव। अनौपचारिकश्रवणम्, अनौपचारिकश्रवणार्थं विषयबहिर्भूतं किन्तु पाठसम्बन्धीय। यथा इदानीं भवता किं प्रचलति, तत्र संस्कृत न्यूस् आगच्छति आकाशवाणी मध्ये,
तं यदा भवन्तः शृण्वन्ति तं संवादं यदा भवन्तः शृण्वन्ति तत् किं वास्तविकरूपेण भवति, तद् औपचारिकं न भवति। एतदपि भवन्तः पश्यन्तु, वास्तविकरूपेण अहं यदा पाठनसमये अनौपचारिक औपचारिक इति शिक्षणं द्विविधं भवति। इत्युक्ते शिक्षाप्रकारद्वयम्, औपचारिक अनौपचारिक निरौपचारिक इति त्रिविधं भवति वास्तविकरूपेण। औपचारिक अफिशियल् भवति, अनौपचारिक इत्युक्ते अनऑफिशियल् भवति। यथा सभा अस्ति, सभामध्ये अथवा सेमिनार् भवति, तत्र ये विषयाः चर्चा भवन्ति तदेव भवति अस्माकम् अनौपचारिकश्रवणं। आवश्यकता नास्ति, किन्तु अस्माकं पाठेन सह सम्बन्धितः अस्ति, अतः ते सर्वे अपि अस्माकं किं भवति न अनौपचारिकः भवन्ति एव। बाधाहीनश्रवण, शब्दप्रदूषणस्थाने उपविश्य पठनं, यत्र शब्दप्रदूषणं नास्ति तस्मिन् स्थाने उपविश्य यदि वयं पठनं कुर्मः तदेव भवति बाधाहीनश्रवणम् इति। अग्रे गच्छामः। सामान्यं चयनात्मक एवं द्विषु भागेषु विभक्तः आसीत्, इदानीं चयनात्मकविषये पश्यामः एव। पाठनकाले शिक्षकः मुखनिःसृतः कांश्चन अंशान् छात्राः ग्रहणं कुर्वन्ति, यथा उदाहरणं कथः। चयनात्मकश्रवणविषये भवन्तः अपि अवगच्छन्ति। यथा अहं पाठनकाले मध्ये मध्ये उदाहरणानि वदामि। उदाहरणानि इत्युक्ते यथा मम महाविद्यालयस्य विषयं वदामि, कथम् अहं तत्र पाठयामि, तत्र छात्राणां रेस्पोण्ड् किं भवति इति, तदेव अस्ति चयनात्मकश्रवणमेव। पठनकाले शिक्षकस्य मुखनिःसृत कांश्चन अंशान् छात्राः ग्रहणं कुर्वन्ति, यथा उदाहरणं कथा। ते अंशाः अपि परीक्षोपयोगिनः न भवन्ति, किन्तु अनेन छात्राणां साधारणज्ञानस्य बुद्धिः भवति। इत्युक्ते चयनात्मक, अहं चयनदृष्ट्या कांश्चन अंशान् वदामि, तथैव भवन्तः तत्सर्वं स्वीकुर्वन्ति। तेन किं भवति इत्युक्ते सामान्यज्ञानस्य वृद्धिः भवति एव। समस्यामूलक नूतनशब्दग्रहण, संरचनात्मकपद, व्याकरणरूप, सन्दर्भवाक्य। चयनात्मकश्रवणमपि पञ्चभागेषु विभक्तः भवति। तद् प्रारम्भिकसमये भवति किं नाम, तद् प्रारम्भिकसमये आगच्छति क्षणमेकं। तद् समस्यामूलकः, नूतनशब्दग्रहण, संरचनात्मकपदग्रहण, व्याकरणरूपः, सन्दर्भवाक्यम्। समस्यामूलकविषये प्रारम्भिकसमये वदति, केचन अंशाः छात्राणां कृते अत्यन्तकष्टसाध्यं समस्यामूलकं भवति। एतादृशान् विषयान् पठनकाले छात्रः मनपूर्वकं शृणोति। समस्यामूलकविषये वदति, केचन अंशाः यथा छात्राणाम् अस्ति कष्टसाध्यं भवति, अत्र संशयः अपि न भवेत् एव। पुनश्च अत्र समस्यामूलकमपि भवति। एतादृशान् अंशान् विषयान् पठनकाले छात्रः मनध्यानपूर्वकं शृणोति। कष्टविषयाः सन्ति, तो एतादृशान् यथा विषयान् यदा वयं पठामः तस्मिन् समये अस्माकं ध्यानं किञ्चित् सम्यक् रूपेण भवेत् एव। अनन्तरमस्ति नूतनशब्दग्रहणं। पठने आगतान् कठिनशब्दान् अर्थं ज्ञातुम् अत्यधिक आवेगेन शृणोति। यदि पठनसमये यदि कश्चन कष्टशब्दः आगच्छति तस्य अर्थं स ज्ञातुं किं करोति, किञ्चित् आवेगेन, स आवेगः इत्युक्ते आकुण्ठया सह शृणोति, तदेव भवति नूतनशब्दग्रहणम् इति। अग्रे अस्ति संरचनात्मकपद। प्रारम्भे कठिनशब्दानाम् अर्थं न जानाति, किन्तु आवश्यकसमये वाक्यव्यवहारं ज्ञात्वा तादृशं पदं रचयति, तदेव अस्ति संरचनात्मकपदम् इति। इत्युक्ते संरचनात्मकपदविषये किं भवति, प्रारम्भिकसमये कठिनशब्दानाम् अर्थं सः न जानाति एव, किन्तु यदा आवश्यकं भवति तस्मिन् समये तस्य वाक्यव्यवहारं कृत्वा तस्य अर्थं सः सम्यक् रूपेण जानाति एव। यथा एकं पदमहं वदामि, यत् अव्ययपदं हि इति। हि इति पदस्य किं वास्तविक अर्थं तु न भवति, अव्ययपदमस्ति, किन्तु यदा वाक्येषु व्यवहारं भवति कर्म हि जीवनं, तेन सः किं करोति, वास्तविकरूपेण तस्य अर्थं सः जानाति एव। व्याकरणरूपः। प्रारम्भिकसमये व्याकरणविषये ध्यानं न ददाति, शिक्षकम् अनुकृत्य रामशब्दवत् अन्यशब्दान् प्रयोगविषये जानाति। यथा वयमपि पश्यामः विद्यालये इदानीं ये शिक्षकाः प्राप्तवन्तः ते अपि एवं कुर्वन्ति, भवन्तः बालकशब्दं स्मरन्तु, तद्वदेव राम, पर्वत, ग्राम इत्यादि सर्वाः भवन्ति इति एव वदति एव। तद् भवति व्याकरणरूपः इति। अग्रे अस्ति सन्दर्भवाक्यम् इति। विषय आलोचनासमये शिक्षकः श्लोकान् सुभाषितानि श्रावयति, तान् स्मृत्वा छात्रः स्वजीवने आचरति। सन्दर्भवाक्य इत्युक्ते कथनसमये काञ्चन लघु लघु श्लोकाः भवन्ति चेत् विषय आलोचना श्लोकान् सः वदति, सुभाषितानि वदति। अहमपि पाठयन् समये मध्ये मध्ये छात्राणाम् उपदेशसमये अपि अहं तान् सुभाषितानि भवन्तु श्लोकान् अपि वदामि, तान् अपि छात्राः किञ्चित् स्मरन्ति एव। एतद् भवति अस्माकं चयनात्मकश्रवणस्य ये पञ्च अंशाः सन्ति एव। छात्रस्य श्रवणकौशलस्य विकासाय स्तरः अपि भवति, किञ्चित् तद् इदानीं पश्यामः एव। स्तरत्रयं तु अस्माकं भवति, प्राथमिक माध्यमिक पुनश्च स्तरद्वयं भवति एव। स्तरत्रयं न द्वयं भवति। उच्चस्तरमध्ये श्रवणकौशलस्य विकासस्य आवश्यकता न भवति एव। प्राथमिकस्तरे यथा शिशुगीतानि सह छात्रः शृणुयुः, पुनश्च अभिनयगीतानि, हास्यवीरकथा इत्यादि सः शृणोति चेत् प्राथमिकस्तरे तस्य विकासः भवति। माध्यमिकस्तरं प्रति यदा आगच्छति तस्मिन् समये शिक्षकः करुण, वीर, हास्य इत्यादि कथा तत्र श्रावयितुं शक्नोति, तेन छात्रस्य अपि विकासः भवितुम् अर्हति एव। अस्तु,
उद्देश्यानि किमस्ति न छात्राः सरलं शुद्धं च संस्कृतं वक्तुं समर्थाः भवेयुः, सरले शुद्धे च संस्कृते स्वीयान् विचारान् लिखितुम् अपि प्रभवेयुः। अस्माकम् उद्देश्यं किं, यः छात्रः अस्ति सः सरलं शुद्धं संस्कृतं भाषया वक्तुं समर्थः भवेत्, पुनश्च सरले न संस्कृतेन शुद्धसंस्कृतेन यथा स्वकीयविचारान् प्रकटितुं समर्थः भवेत् एव। श्रवणकौशलस्य विकासद्वारा किं किं भवति इत्युक्ते छात्राणां मानसिकविकासः भवति, छात्राः नूतनान् शब्दान् अपि जानन्ति, तेषां शब्दकोशस्य बुद्धिः भवति। कदाचित् प्रश्नः आगच्छति, शब्दकोशस्य वृद्धिः केन कौशलेन भवति इत्युक्ते श्रवणकौशलद्वारा। मानसिकविकासः भवति, पुनश्च नूतनशब्दानाम् अर्थमपि ज्ञातुं सः अर्हति एव। शिक्षां प्रति तेषाम् आग्रहः वर्धते, तेषाम् उच्चारणे शुद्धता आगच्छति। ये खलु पठन्ति तेषां शिक्षां प्रति किं भवति चेत् तेषाम् आग्रहः वर्धते, पुनश्च तेषाम् उच्चारणशुद्धता अपि शनैः शनैः आगच्छति एव। अनन्तरं वादविवादः, छात्रः स्वविचारान् तर्कान् च समुचितशैल्यां प्रकटयितुं समर्थः भवति। यः छात्रः भवति सः अग्रे अपि किं करोति, सम्यक् रूपेण स्वकीयं वादविवादः इत्युक्ते डिबेट् द्वारा भवतु अथवा तर्कद्वारा भवतु स्वकीयं मतम् प्रकटयितुं सः समर्थः भवति एव। केचन प्रश्नाः सन्ति, ये प्रश्नाः खलु विगतेषु वर्षेषु आगताः आसन्, तान् इदानीं चर्चयामः एव। किं भाषणकौशलं न भवति, भाषणकौशलं क्षम्यताम्, भाषणकौशलसम्पर्के आगतं प्रश्नः। हाँ, सामान्यश्रवणस्य विभागे अन्तर्भुक्तः। सामान्यश्रवणे एतेषु कः अन्तर्भुक्तं भवति, 2018 वर्षे आगतमेव। एकाग्रश्रवणं, सन्दर्भवाक्यश्रवणं, समस्यामूलकश्रवणम् अथवा व्याकरणरूपश्रवणम् इति। सामान्यश्रवणस्य अन्तर्भुक्ते कः एतेषु आगच्छति इति प्रश्नं करोति एव। तो अत्र वास्तविकरूपेण श्रवणकौशलं द्विविधम्, एकमस्ति सामान्यश्रवणम्, अपरम् एकमस्ति चयनात्मकश्रवणं। सामान्यश्रवणेषु पञ्चविभागाः ये सन्ति ते भवन्ति पर्याप्तश्रवणं, शान्तचित्तश्रवणं, एकाग्रश्रवणं, अनौपचारिकश्रवणं, बाधाहीनश्रवणं। तो एतेन व्याजेन एतस्य मूलं किं भवति, सम्यक् उत्तरं किं भवति न एकाग्रश्रवणं। किं भवति, एकाग्रश्रवणम् इति। परवर्तिसमये अस्ति अनौपचारिकश्रवणं। किम् अनौपचारिकश्रवणं यत् अस्ति तत् किम् अस्ति, विषय अतिरिक्तं किन्तु पाठसम्बन्धी एकाग्रचिन्तनं, शब्दप्रदूषणं विना श्रवणम् अथवा पर्याप्तश्रवणं। ते अत्र सम्यक् विकल्पः किं भवति, अत्र विकल्पः आगच्छति एव विषय अतिरिक्त किन्तु पाठसम्बन्धी इति। एकाग्रचित्त एकाग्रश्रवणस्य अन्तर्भुक्तं भवति। शब्दप्रदूषणेन विना श्रवणं, बाधाहीनश्रवणम् इति आगच्छति, यत् खलु अस्माकं सामान्यश्रवणस्य अन्तर्भुक्तं भवति। पर्याप्तश्रवणं, पर्याप्तश्रवणमेव भवति, वारं वारम् एकं विषयं वारं वारं श्रवणम् इति आगच्छति एव। किं चयनात्मकश्रवणस्य अन्तर्गतं भवति, 2016 वर्षे एव आगतमासीत् प्रश्नः। चयनात्मकश्रवणस्य अन्तर्गतं भवति नूतनशब्दग्रहणं, बहुवारश्रवणं, शान्तचित्तश्रवणं, बाधाहीनश्रवणं। वदामः अत्र सम्यक् उत्तरं किं भवति, चयनात्मकश्रवणस्य अन्तर्भुक्तम् इति प्रश्नं करोति एव। हाँ, चयनात्मकश्रवणे किम् आगच्छति, प्रारम्भिकसमये समस्यामूलकं, नूतनशब्दग्रहणं, पुनश्च संरचनात्मकपदः, व्याकरणरूपः, पुनः सन्दर्भवाक्यम् इति। तेन व्याजेन अत्र किं भवति, अत्र सम्यक् विकल्पः किं भवति, नूतनशब्दग्रहणम् इति। इतोपि केचन प्रश्नाः सन्ति एव, 4-5 प्रश्नाः सन्ति। एकं विषयं वारं वारं श्रवणम् इति उच्यते। किं, वारं वारं यदि एकं विषयं यदि शृण्वन्ति ते तद्भवति पर्याप्तश्रवणम् इति। एकाग्रश्रवणं डे श्रवणस्य अन्तर्भुक्तम्। एकाग्रश्रवणं कस्य श्रवणस्य एकः अन्तर्भुक्तः भवति एव, पर्याप्तश्रवणस्य, शान्तचित्तश्रवणस्य, सामान्यश्रवणस्य अथवा अनौपचारिकश्रवणस्य। वदामः अत्र एकाग्रश्रवणं कस्य अन्तर्भुक्तं भवति, एकाग्रश्रवणम्। एकाग्रश्रवणम् अस्माकं किं सामान्यश्रवणस्य एव किं भवति, एकम् अंशः भवति एव। क्षणमेकं, हाँ, विषयबहिर्भूतं किन्तु पाठसम्बन्धि एतादृशश्रवणं किम् इति उच्यते, तद्भवति अनौपचारिकं, विषयेन सह सम्बन्धितं किन्तु पाठात् किञ्चित् भिन्नं, तद्भवति अनौपचारिकश्रवणं। शिशुगीतानि, अभिनयगीतानि, हास्यवीरकथाश्च कस्मिन् स्तरे पाठनीयं, शिशु हास्यकथा इत्यादि विषयः कुत्र पाठनीयम् इत्युक्ते भवति एव प्राथमिकस्तरे। प्राथमिकस्तरे एव शिशुः गीतानि शृणोति, अभिनयगीतानि शृणोति, हास्यवीरकथाः शृणोति, अतः ते विषयाः तत्र एव पाठनीयाः एव। तो मित्राणि, ये केपि एतावत्पर्यन्तम् उपस्थिताः सन्ति तेषां कृते पुनरेकवारं बहु धन्यवादः। भवन्तः लिङ्क् स्वकीयमित्रैः सह शेर् कुर्वन्तु, येन बहूनाम् उपकारः भविष्यति। मिलामः अग्रिमसत्रे, तत्र इतोपि कांश्चन प्रश्नान् आलोचनां कुर्मः। तावत्पर्यन्तं धन्यवादः, शुभरात्रिः।